शब्दार्थ स्फुरन्ति शब्दार्थ संपद उदारतरा स्फुरन्ति विघ्नच्छिदस्तु भगवान् सगणाधिनाथः विघ्नच्छिदस्तु भगवान् सगणाधिनाथः गंगातरंगरमणीयजटाकलापं गंगातरंगरमणीयजटाकलापं गौरीनिरन्तरविभूषितवामभागं नारायणप्रियमनङ्गमदापहारं नारायणप्रियमनङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं वाराणसीपुरपतिं भज विश्वनाथं। नमो नमः सर्वेभ्यः, नमः सभाभ्यः। इदानीम् उत्तर प्रदेश संस्कृत संस्थानद्वारा सद्यस्क संस्कृत भाषा शिक्षण कक्षान्तर्गतम् इदं प्रेरणासत्रं प्रचलति। बहवः आचार्याः, विद्वांसः, सुधीजनाः, प्रतिभागिनः, विद्यार्थिनः अथ च अन्ये श्रोतारश्च इदानीं विद्यमानाः सन्ति। वस्तुतः संस्थानस्य संरक्षकरूपेण अस्माकं निदेशकाः, संस्थानस्य उत्तर प्रदेश संस्कृत संस्थानस्य निदेशकवर्याः एवञ्च अत्र बहवः प्रशिक्षकाः वर्तन्ते। तेषु डॉक्टर स्तुति गोस्वामी महोदयाः वर्तन्ते, दीपमाला तिवारी महोदयाः वर्तन्ते, अथ च विनय कुमार तिवारी वर्याः, एवमेव श्री ओमदत्त द्विवेदी वर्याः प्रशिक्षकरूपेण वर्तन्ते। इदानीम् अन्येपि अस्माकं प्रतिभागिनः, अन्येपि अस्माकं विद्यार्थिनः ये सद्यस्क संस्कृत भाषा शिक्षण कक्षां स्वीकुर्वन्ति। मित्राणि, संस्कृत भाषायाः सद्यः शिक्षणं कथं भवेत् इति वस्तुतः वर्तमान समयस्य आवश्यकता। संस्कृत भाषायाः शिक्षणम् अवश्यमेव भवेत् इति अस्माकं सर्वेषामेव चिन्तनं। वस्तुतः प्राचीनकाले इदं किंवदन्ति आसीत् यत् अस्माकं संस्कृतस्य साहित्यम् अत्यन्तं कठिनम् आसीत्। काठिन्यं साहित्यं पठित्वा अत्यन्तं काठिन्यम् अनुभूयते स्म। परन्तु इदानीं समयस्य आवश्यकता सरल संस्कृत माध्यमेन संभाषणस्य प्रचारः प्रसारः भवेत् इति। तस्मिन्नेव क्रमे उत्तर प्रदेश संस्कृत संस्थानं, केंद्रीय संस्कृत विश्वविद्यालय इत्यादयः संस्थाः संस्कृत भाषा प्रशिक्षणं प्रचालयन्ति इति प्रायः दरीदृश्यते। किन्तु सर्वैः चिन्तनीयं यत् संस्कृत भाषायाः अध्ययनस्य का आवश्यकता इदानीम्, एवञ्च संस्कृतं नाम किम्। भाषाम् अधीत्य भाषां वयं पठामः, साहित्यं वयं पठामः, परन्तु भाषाम् अधीत्य उपाधिं स्वीकृत्य का आवश्यकता, किं किं लभते, किं किं तत्र प्राप्यते साहित्येन भाषया वा। एवञ्च अस्माकं संस्कृत भाषायाः साहित्यस्य च साम्प्रतिकी स्थितिः कीदृशी वर्तते इति स्वस्थ परंपरया, स्वस्थ मनसा अवश्यमेव चिन्तनीयं सर्वैः। यतो हि वर्तमानं कीदृशं संस्कृतस्य इति सर्वैः अभिबुध्यते। यतो हि वयं जानीमः संस्कृतं नाम दैवी वाक्। प्रायः अहं वच्मि इयं देववाणी अस्ति, गीर्वाणवाणी अस्ति, देवानां भाषा अस्ति, परन्तु
सदैव अहं चिन्तयामि यत् अस्माकं भाषा कदा भविष्यति। केवलं देवानामेव भाषा अस्ति, अस्माकमपि भाषा आसीत् न, परन्तु इदानीं कीदृशी स्थितिः। परन्तु अत्यन्तं प्रमोदस्य विषयः यत् उत्तरप्रदेश संस्कृत संस्थानम् एवञ्च अन्याः अपि संस्थाः वर्तन्ते, याः संस्थाः संस्कृत संभाषणस्य शिबिराणि, संस्कृत भारती संस्थापि वर्तते, शिबिराणि चारयति सा। परन्तु स्वस्थ मनसा चिन्तनीयं यत् कावश्यकता, यतो हि संस्कृतम् अस्माकं प्राणभूता भाषा, अस्माकं भारतस्य गौरवं। संस्कृतं विना भारतस्य कल्पना नैव अस्ति, नैव कर्तुं शक्यते। परन्तु वर्तमानं येन प्रकारेण पाश्चात्य संस्कृतिः सर्वत्र दरीदृश्यते, सर्वत्र व्याप्यते इति वस्तुतः चिन्तायाः अयं विषयः चिन्तनीयं। तत्र संस्कृतम् अस्माकं दैवी भाग अस्ति, परन्तु अस्माकमेव भाषा भवेत्। अस्मिन् विषये प्रायः सर्वैः अत्यन्तं प्रयासः करणीयः। एवञ्च उच्यते न, भारतस्य प्रतिष्ठेदे संस्कृतं संस्कृतिस्तथा। संस्कृतम् अस्माकं प्रतिष्ठा, संस्कृतेन प्रतिष्ठा तु वर्तते एव, संस्कृत्या अपि प्रतिष्ठा वर्तते। एवञ्च संस्कारेणापि अस्माकं किं भवति न, पहचान इति। सर्वे जानन्ति, अस्माकं भारतस्य संस्कारैः जानन्ति कीदृशः अस्माकं संस्कारः। तैः संस्कारैः प्रायः सम्पूर्णमपि विश्वं जानाति। अस्माकं संस्कृतम्, अस्माकं संस्कृतिः अस्माकं का? तत्र मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव। अस्माकम् अत्र माता वस्तुतः देवतारूपेण पूज्यते, पिता देवतारूपेण पूज्यते, गुरुः देवतारूपेण पूज्यते। इयमस्माकं संस्कृतिः। एवञ्च आचार्यः, गुरवः तत्र देवतारूपेण पूज्यते। अध्ययनस्यापि अस्माकं महत्त्वं वर्तते। कीदृशम् अध्ययनं? तदानीं तत्काले वस्तुतः अस्माकं ऋषयैः यत् लिखितम् अधुना वर्तमान समये किं तथाविधं लिख्यते, तथाविधं कार्यं भवति न भवति। वस्तुतः आचार्याः सन्ति, साहित्यकाराः सन्ति, लेखकाः सन्ति, परन्तु तदानीन्तने काले यद् लिखितं तादृशम् इदानीं नैव दृश्यते। अत एव सर्वैः अत्यन्तम्, अहं तु वदामि, प्रायः अस्माकं महाविद्यालये संस्कृतैः विशेषरूपेण प्रयासः कर्तव्यः। यतो हि संस्कृतस्य कीदृशी स्थितिः वर्तमानसमये, अत एव विशेषः प्रयासः कर्तव्यः। अन्येषां विषयाणां तादृशी स्थितिर्नास्ति। हिन्दीभाषायाः ये विद्वांसः वर्तन्ते तेऽपि चिन्तयन्ति हिन्दीभाषायाः कीदृशी स्थितिः। हिन्दीभाषायाः अपि स्थितिः सम्यक् नास्ति इति तु सत्यमेव। यदि हिन्दीभाषायाः नास्ति चेत् तर्हि संस्कृतस्य कथम्? अत एव अस्माकं परमदायित्वं, सौभाग्यं तु अस्ति एव अस्माकं, यद् वयं संस्कृतं पठामः, संस्कृते अस्माकम् अनुरागः, इदं सौभाग्यम् अस्माकं। परन्तु दायित्वमपि, इदं दायित्वम् अस्माभिः संस्कृतस्य उपकारः कर्तव्यः। अस्माभिः संस्कृतेन अस्माकम् उपकारः क्रियते। अत एव अस्माकमपि दायित्वं यत् संस्कृतोपरि अस्माभिः विशेषप्रयासः कर्तव्यः। एवमेव संस्काराणां विषये प्रायः सर्वैः उच्यते, अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। प्रायः एतत्तु दृश्यते एव, साम्प्रतिके कालेपि दृश्यते। परन्तु एकम् उदाहरणमस्ति न, कश्चन वैदेशिकः आसीत्। अहं प्रायः साहित्ये पठामि। कश्चन वैदेशिकः आसीत्, तेनोक्तं यदि भारते शासनं कर्तव्यम् अस्ति चेत् तर्हि किमावश्यकम्? तत्र आवश्यकं संस्कृतस्य ह्रासः भवेत्, संस्कृते ह्रासः भवेत्, संस्काराणां ह्रासः भवेत्। तदानीम् एव भारतस्योपरि शासनं भवितुं शक्नोति। एषा स्थितिः अस्माकं, यद् महत्त्वं
संस्कारैः महत्त्वं संस्कृतेः संस्कृत्या महत्त्वम् एवमेव संस्कृतेनैव महत्त्वम् अस्ति अस्माकं। प्रायः अस्माकं साहित्ये धर्मस्य चर्चा क्रियते। वस्तुतः गोष्ठीषु गच्छामि, धर्मस्य चर्चा प्रायः भवति। को नाम धर्मः? अत्र प्रायः दृश्यते समाजे हिन्दूधर्मः, इस्लामधर्मः, एवञ्च बौद्धधर्मः, जैनधर्मश्च। परन्तु चिन्तनीयं तत्र धारणात् धर्म इत्याहुः, धर्मो धारयते प्रजा। धारणायाः नाम धर्म, धारणेन धर्मः प्रचलति, एवञ्च तेनैव धर्मेण प्रजाः पाल्यते, प्रजाः पाल्यते। अतएव धर्मम् अनुसरति चेत् तत्र पालनम् आवश्यकम्। कस्य पालनं? तत्र दशकं धर्मलक्षणम् इति उच्यते। धृतिक्षमा दमोस्तेयं शौचमिन्द्रिय निग्रहः धीरविद्या सत्यमक्रोधो दशकं धर्मलक्षणम्। तत्र धर्माणि 10: धृतिः, क्षमा, दम, अस्तेय, शौच, इंद्रिय निग्रह, धीः, विद्या, सत्य, परक्रोधश्च। एतेषां समेषामेव पालनम् अस्माकं जीवने अवश्यमेव भवेत् इति चिन्तनीयम्। केवलं शास्त्रं मुखे एव न स्यात्, व्यवहारे, आचारे व्यवहारेऽपि शास्त्रस्य अनुकरणम् अवश्यमेव कर्तव्यम्। यतो हि उच्यते न, पुस्तकस्था तु या विद्या परहस्तगतं धनं, कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। तो अतएव केवलं विद्या पुस्तकस्था एव न स्यात्, परह पुस्तकस्था एव विद्या न स्यात्, तस्याः विद्यायाः प्रसारः, तस्याः विद्यायाः परिपालनम् अस्माकं जीवने अवश्यमेव भवेत् इत्यस्माभिः अवश्यमेव चिन्तनीयम्। भवन्तः सर्वेपि ये प्रतिभागिनः विद्यार्थिनः सन्ति, सर्वेपि संस्कृतस्य अध्ययनं कुर्वन्तु, प्रतिदिनं सम्भाषणं कुर्वन्तु। भाषणेनैव भाषा आयाति। प्रायः बारं वाक्यानाम् उच्चारणेनैव भाषा आयाति, अभ्यासेन भाषा आयाति। अस्माकं गौरवं यद् वयं संस्कृतज्ञाः संस्कृतं भाषाम् अनुचरामः, एषा स्थितिः। अथ च संस्कृते प्रायः भवन्तः सर्वेपि संस्कृतज्ञाः प्रचारं प्रसारं कुर्वन्तु। संस्कृते रोजगाराणां कीदृशी स्थितिः? प्रायः रोजगार, यतो हि वर्तमान समये अयं समयः आधुनिको समयः, इदानीं रोजगाराणां चर्चा क्रियते। यदि यस्मिन् विषये रोजगाराः सन्ति सैव विषयः पूज्यः, रोजगाराः न सन्ति स विषयः न पूज्यः। अतएव रोजगाराणां विषये भवन्तः सर्वेपि चर्चां कुर्वन्तु। सर्वैः सह ये अस्माकं भवन्तः क्षेत्रे निवसन्ति ये जनाः सन्ति, ये संस्कृतं न जानन्ति, तैः सह चर्चां कुर्वन्तु। संस्कृते रोजगाराणां स्थितिः कीदृशी स्थितिः भवति। तो अतएव रोजगाराणां विषये पश्यामश्चेत् विविधेषु क्षेत्रेषु रोजगाराः सन्ति। संस्कृते संस्कृताध्ययनेन रोजगाराः लभ्यन्ते। तो अतएव रोजगारेषु पश्यामश्चेत् वस्तुतः भवन्तः जानन्ति अस्माकं विश्वे, अस्माकं देशे एव 3 केन्द्रीय विश्वविद्यालयाः वर्तन्ते। 3 केन्द्रीय विश्वविद्यालयाः केवलं भाषायाः एकस्याः। एवञ्च 17 राज्य विश्वविद्यालयाः वर्तन्ते संस्कृतस्यैव केवलं राज्य विश्वविद्यालयाः। अहं प्रायः संकेतं करोमि यत् समग्रेपि विश्वे, समग्रेपि भारते, विश्वे न भारते कस्याश्चित् भाषायाः कृते एतादृशाः विश्वविद्यालयाः न लभ्यन्ते। केवलं भाषायाः, एकस्याः भाषायाः कृते 20 विश्वविद्यालयाः वर्तन्ते केवलं संस्कृतस्यैव, हिंदी भाषायाः एव न। एवञ्च अन्येषु विश्वविद्यालयेषु संस्कृत विभागाः वर्तन्ते। एवञ्च विविधस्तरेषु संस्कृतं पाठ्यते, भवन्तः जानन्ति। एवञ्च एतेषां विषयाणां भवन्तः सर्वे प्रचारं प्रसारं कुर्वन्तु।
इदम् अस्माकं दायित्वं परम दायित्वं यत् प्रचार प्रसार वर्तमान समयः प्रचारस्य केवलं प्रचारस्य वर्तमान समयः ये जो दिखता है सो बिकता है इति किंवदन्ति कथमस्ति वर्तमान समय इदमेव दृश्यते। तो अतएव तथाविधमेव अस्माभिः प्रयासः करणीयः। एवमेव प्राशासनिक क्षेत्रेषु अवसराः संस्कृतज्ञानां कृते वर्तते। एवञ्च अध्यापनेऽपि अवसराः वर्तन्ते, अनुसन्धानसहायकरूपेण अवसराः वर्तन्ते। वयम् अनुसन्धानसहायकाः भवितुम् अर्हन्ति। एवञ्च सेनायां धर्मगुरुः अपि भवति, तत्रापि संस्कृतज्ञाः एव गच्छन्ति। एवञ्च अनुवादकरूपेण अवसराः वर्तन्ते, अनुवादकोऽपि भवितुं शक्नोति संस्कृतज्ञः। एवञ्च योगशिक्षकरूपेण अवसराः वर्तन्ते। एवमेव पत्रकाररूपेणापि तत्र अवसराः वर्तन्ते। इदानीं तु ब्लॉगर भवति न, तो अतएव संस्कृत ब्लॉगर यदि संभाषणं शिक्षते चेत्, संभाषणं जानाति चेत्, तर्हि ब्लॉगर संस्कृत ब्लॉगर भवितुं शक्नोति इति अवसरः अस्माकं रोजगारस्य। वैकल्पिकोऽपि अवसरः अयम्। एवञ्च लेखकरूपेण, सम्पादकरूपेण, प्रकाशकरूपेण संस्कृतज्ञानां कृते एते विविधाः अवसराः वर्तन्ते। एवञ्च लिपिकरूपेण अपि भवितुं शक्नोति, तत्र अवसराः वर्तन्ते। एवमेव ज्योतिष, वस्तुतः संस्कृतज्ञानां विषये एषा किंवदन्ती अस्ति। वयं वस्तुतः एतादृशी स्थितिः केवलं पाण्डित्यस्य भाषा वर्तते। इयं भाषा केवलं पाण्डित्यस्य, ज्योतिषस्य, कर्मकाण्डस्य, कथा वाचनस्य, श्रीमद्भागवतस्य एवमेव न। अस्माकं विशालं वाङ्मयं वर्तते, संस्कृत वाङ्मयं। तस्य वाङ्मयस्य चर्चा सर्वैः कारितव्या। सर्वैः यदि चर्चा क्रियते चेत् महान् प्रभावो भविष्यति, जनेषु समाजे महान् प्रभावो भविष्यति। एवञ्च पौरोहित्यं तु अस्ति एव, कथावाचकः भवितुं शक्नोति, उपदेशकः, संस्कृतगायकः, संस्कृतगीतानां गायकः इदानीं प्रचलति। एवञ्च वास्तुसलाहकाररूपेण, समाजशास्त्रीरूपेण षड्दर्शनं वर्तन्ते। षड्दर्शनम् अतएव दार्शनिकोऽपि भवितुं शक्नोति। एवञ्च अन्वेषकरूपेण, उद्योगपतिरूपेण बाबा रामदेवं जानन्ति भवन्तः। बाबा रामदेवः अयं योगगुरुः आसीत्, केवलं योगगुरुः, परन्तु इदानीम् उद्योगपतिः, योगेन उद्योगपतिः कथं भवितुं शक्नोति। एतदर्थं बाबा रामदेवस्य जीवनम् अवश्यमेव अस्माभिः अध्येतव्यम्। अस्माभिः अवश्यमेव कथम् अनेन एतादृशो विस्तारः कृतः, तो अतएव चिन्तनीयम् अस्माभिः। किम्? एवमेव अन्वेषकरूपेण, अन्वेषणेऽपि संस्कृतज्ञानां कृते अवसराः वर्तन्ते। सांस्कृतिकराजदूतः विश्वे भारतात् एको समग्रेऽपि विश्वे प्रत्येकस्मिन् देशे भारतात् एकः सांस्कृतिकराजदूतो तत्र गच्छति, तत्र निवसति। सांस्कृतिकराजदूतः, तत्र संस्कृतज्ञानां कृते अवसरः वर्तते। यः संस्कृतं जानाति, संस्काराणां जानाति, तस्य कृते तत्र अवसरः वर्तते। फैमिली एडवाइजर, अस्मिन् समये परिवाराणां विघटनं भवति, प्रायः दृश्यते। न्यूक्लियर फैमिली इति चर्चा भवति, एकल परिवारः। तो अतएव तत्र संस्कृतज्ञानां कृते अवसरः, तेषां कृते, परिवाराणां कृते मार्गदर्शनं संस्कृतज्ञाः एव दातुं शक्नुवन्ति इति अस्माभिः चिन्तनीयम्। आयुर्वेद चिकित्सा वैद्यरूपेण, एवञ्च आयुर्वेद शिक्षकरूपेणापि अवसराः अस्माभिः संस्कृतज्ञानां कृते उपलभ्यन्ते। प्राकृतिक चिकित्सारूपेण बहुषु क्षेत्रेषु अवसराः वर्तन्ते अस्माभिः सर्वैः इति अवश्यमेव ध्यातव्यम्।
ध्येयं यत् केषु केषु क्षेत्रेषु अवसराः वर्तन्ते एवञ्च एतेषाम् अवसराणां प्रायः उच्यते न संस्कृते रोजगाराः न सन्ति। कथं न सन्ति रोजगाराः? कार्याणि कुर्वन्ति जनाः संस्कृतज्ञाः येऽपि संस्कृतं जानन्ति तेषां कृते रोजगारस्य अवसराणां न्यूनता नास्ति। अत एव प्रचारः प्रसारः अवश्यमेव कर्तव्यः भवतां समेषां कृते। एवञ्च अस्माकं विशेषरूपेण डॉक्टर स्तुति गोस्वामी महोदयां प्रति हृदयेन कार्तज्ञं विज्ञापयामि, धन्यवादं विज्ञापयामि यद् भवतां समेषां समक्षम् अस्माभिः अवसरः लब्धः। अत एव निश्चितरूपेण समेषां कृते धन्यवादः। एवञ्च वर्धापनानि येऽपि प्रतिभागिनः सन्ति, आचार्याः सन्ति, विद्यार्थिनः सन्ति, समेषां कृते अत्यन्तं विनम्रभावेन कार्तज्ञं धन्यवादं विज्ञापयामि। नमो नमः सर्वेभ्यः।